अथ एकोनत्रिंशः सर्गः। अथ तस्याप्रमेयस्य वचनं परिपृच्छतः विश्वामित्रो महातेजा व्याख्यातुमुपचक्रमे। इह राम महाबाहो विष्णुर्देव नमस्कृतः, वर्षाणि सुबहूनीहं तथा युगशतानि च। तपश्चरणयोगार्थ मुवाससु महातपाः, एष पूर्वाश्रमो राम वामनस्य महात्मनः। सिद्धाश्रम इति ख्यातः सिद्धो यत्र महातपः, एतस्मिन्नेव काले तु राजा वैरोच निर्बलिः निर्जित्य दैवतगणान् सेन्द्रान् सह मरुद्गणान् कारयामास तद्राज्यम् त्रिषु लोकेषु विश्रुतः। यज्ञम् चकारसु महान् असुरेन्द्रो महाबलः, बलैस्तु यजमानस्य देवाः साग्निपुरोगमाः। समागम्य स्वयम् चैव विष्णुमूचुरिहाश्रमे। बलिर्वैरोच निर्विष्णो यजते यज्ञमुत्तमम्, असमाप्तव्रते तस्मिन् स्वकार्यमभिपद्यताम्। ये चैनमभिवर्तन्ते याचितार इतस्ततः, यच्च यत्र यथावच्च सर्वं तेभ्यः प्रयच्छति। सत्वं सुरहितार्थाय मायायोगमुपाश्रितः, वामनत्वं गतो विष्णो कुरु कल्याणमुत्तमम्। एतस्मिन्नन्तरे राम कश्यपोऽग्निसमप्रभः, आदित्यासहितो राम दीप्यमान इव ऊजसा। देवी सहायो भगवान् दिव्यं वर्षसहस्रकं, व्रतं समाप्य वरदं तुष्टाव मधुसूदनम्। तपोमयं तपोराशिं तपोमूर्तिं तपात्मकं, तपसा त्वां सुतप्तेन पश्यामि पुरुषोत्तमम्। शरीरे तव पश्यामि जगत्सर्वमिदं प्रभो, त्वमनादिरनिर्देश्यस्त्वामहं शरणं गतः। तमुवाच हरिप्रीतः कश्यपं धूतकल्मषं, वरं वरय भद्रन्ते वरार्होऽसि मतो मम। तच्छ्रुत्वा वचनं तस्य मारीचः कश्यपोऽब्रवीत्, आदित्यादेवतानां च मम चैवानुयाचितम्। वरं वरद सुप्रीतो दातुमर्हसि सुब्रत, पुत्रत्वं गच्छ भगवन्नदित्या मम चानघ। भ्रान्ता भवयवीयांस्त्वं शक्रस्यासुरसूदन, शोकार्तानां तु देवानां साहाय्यं कर्तुमर्हसि। अयं सिद्धाश्रमो नाम प्रसादात्ते भविष्यति, सिद्धे कर्मणि देवेश उत्तिष्ठ भगवन्नितः। अथ विष्णुर्महातेजा आदित्यां समजायत, वामनं रूपमास्थाय वैरोचनिमुपागमत्। त्रीन् पदानथ भिक्षित्वा प्रतिगृह्य च मेदिनीम्, आक्रम्य लोकान् लोकार्थी सर्वलोकहिते रतः। महेन्द्राय पुनः प्रादान्नियम्य बलिमोजसा, त्रैलोक्यं स महातेजाश्चक्रे शक्रवशं पुनः।
तेनैव पूर्वमाक्रांत आश्रमः श्रमनाशनः मयापि भक्त्या तस्यैव वामनस्योपभुज्यते। एनमाश्रममायान्ति राक्षसा विघ्नकारिणः अत्र ते पुरुषव्याघ्र हन्तव्या दुष्टचारिणः। अद्य गच्छामहे राम सिद्धाश्रममनुत्तमम् तदाश्रमपदं तात तवाप्येतद्यथा मम। इत्युक्त्वा परमप्रीतो गृह्यरामं सलक्ष्मणं प्रविशन्नाश्रमपदं व्यरोचत महामुनिः। शशीव गतनीहारः पुनर्वसु समन्वितः। तं दृष्ट्वा मुनयः सर्वे सिद्धाश्रमनिवासिनः उत्पत्योत्पत्यसहसा विश्वामित्रमपूजयन् यथार्हं चक्रिरे पूजां विश्वामित्राय धीमते तथैव राजपुत्राभ्यामकुर्वन्नतिथिक्रियाम्। मुहूर्तमथ विश्रान्तौ राजपुत्रावरिन्दमौ प्राञ्जलिमुनिशार्दूल मूचतु रघुनन्दनौ। अद्यैव दीक्षां प्रविश भद्रन्ते मुनिपुङ्गव सिद्धाश्रमोऽयं सिद्ध स्यात् सत्यमस्तु वचस्तव। एवमुक्तो महातेजा विश्वामित्रो महानृषिः प्रविवेश तदा दीक्षां नियतो नियतेन्द्रियः। कुमाराविवतां रात्रि मुषित्वा सुसमाहितौ प्रभातकाले चोत्थाय पूर्वां सन्ध्यामुपास्य च प्रशुची परमं जाप्यं समाप्य नियमेन च हुताग्निहोत्रमासीनं विश्वामित्रमवन्दत। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकोनत्रिंशः सर्गः।